सदा राम रामेति रामामृतन्ते सदा राममानन्दनिश्यन्दकन्दं पिबन्तं नमन्तं सुदन्तं हसन्तं हनुमन्तमन्तर्भजेतं नितान्तम् हरलीलावताराय शङ्कराय वरोजसे कैवल्यकलनाकल्पतरवे गुरवे नमः। भगवद्गीता समस्त लोके अत्यंतं प्रसिद्धा। सर्वान् मानवान् उद्दिश्य स्वयं भगवान श्री कृष्णः अर्जुनं निमित्तीकृत्य उपदिष्टवान्। एनमंशं श्री शंकरभगवत्पादाचार्याः स्वभाष्ये लिखन्ति। तादृशस्य ग्रन्थस्य जयन्ति निमित्तं कालट्यां श्री शृंगेरी शंकरमठस्य आश्रये तथा शांकरज्योति आश्रये च विद्यार्थिनः सर्वे संभूय गीतापारायणं कुर्वन्ति इति ज्ञात्वा वयम् अत्यन्तं सन्तोषम् अनुभवामः। गीताशास्त्रश्रवणे सर्वेषामस्ति अधिकारः। बालाः भवन्तु, युवानः भवन्तु, वृद्धाः भवन्तु, ये केऽपि भवन्तु। तत्रापि बाल्यावस्थायां ये गीतां पठन्ति, अध्ययनं कुर्वन्ति, तत्तु अत्यन्तप्रमोदाय। कारणं गीताशास्त्रे सर्वान् उद्दिश्य उपदेशः यः कृतः स तु अनुष्ठानार्थम् उपदेशः। सः उपदेशः बाल्यादारभ्य यदि अनुष्ठीयते तदा अवश्यं सर्वे जनाः आनन्दम् अनुभवितुम् अर्हन्ति। वृद्धावस्थायां तु अनुष्ठानम् अत्यन्तं दुष्करम्। इत्यतः विद्यार्थिनः गीताजयन्ती दिने एतत् पारायणं कुर्वन्ति इति तु महते प्रमोदाय। श्रीकृष्णः कुतो वा एनम् उपदेशम् उपदिष्टवान् इति विचार्यमाणे तत्र श्री शंकरभगवत्पादाः कथयन्ति, सर्वेषां शोकं मोहञ्च दूरीकर्तुं निवारयितुम् अयम् उपदेशः इति। व्यक्तिजीवने यदि शोकः अथवा मोहः भवति तदा व्यक्तिजीवनं विकसितुं भवितुं नार्हति। व्यक्तेः जीवने यदि एतौ द्वौ दूरीक्रियेते तदा अवश्यं व्यक्तिः स्वजीवनं सार्थकं कर्तुमर्हति। इत्यतः यदा अर्जुनस्य युद्धक्षेत्रे युद्धाय प्रवृत्तस्य तत्रापि दुःखं, शोकः, मोहः सर्वं युगपद् भगवता दृष्टं। तदा एतन्निवारणाय तत्रापि निमित्तीकृत्य गीतोपदेशं कृतवान्। इत्यस्य तात्पर्यमिदमस्ति,
सर्वस्यापि जीवने यदा मोहः अथवा शोकः भवति तदा तन्निवारणार्थं गीतोपदेशः अत्यन्तम् आवश्यकः। अत एव अद्यापि भगवद्गीतायाः एतावत् महत्त्वं। तदर्थं श्रीकृष्णः कान् उपायान् आश्रितवान् इति विचार्यमाणे आरम्भतः अपि वयं द्रष्टुं शक्नुमः। कर्मयोगम् उक्तवान्। ये कर्मणि अर्हाः तेषां तु कर्मयोगः अत्यन्तम् आवश्यकः। कर्मयोगं परित्यज्य यदि कर्म कश्चित् करोति तदा तस्य अवश्यं शोकः मोहश्च भवतः। स एव कर्मयोगं यदा आचरति तदा शोकस्य मोहस्य नाशं कर्तुं स एव समर्थः भवति। इत्यद् रहस्यमस्ति तद् गीतायां कर्मयोगत्वेन श्रीभगवान् उपदिशति। तदुत्तरं वयं पश्यामः ज्ञानस्य उपदेशः। समग्रस्य दुःखस्य परिपूर्णतया निवारणं यदा ज्ञानम् अस्माभिः प्राप्यते तदा एव भवति। दुःखस्य मूलमस्ति अज्ञानम्। अतः अज्ञानं दूरीकर्तुम् एक एव उपायः ज्ञानस्य अवाप्तिः इति कारणतः ज्ञानोपदेशं कृतवान्। परन्तु ज्ञानोपदेशार्थं काचित् अर्हता अपेक्षिता। सा अर्हता कर्मयोगद्वारा भवितुमर्हति। अतः कर्मयोगः अपि गीतायाम् उपदिष्टः। एतेन सह योगमार्गस्यापि उपदेशं वयं पश्यामः। चित्तशुद्धौ योगस्यापि महत्त्वपूर्णं पात्रमस्ति। शास्त्रेषु दृश्यते, उपनिषत्स्वपि दृश्यते। भगवानपि स्वयम् अत्र योगशास्त्रमपि किञ्चिदिव सूक्ष्मरूपेण उपदिष्टवान्। एवमेव भक्तिविषयेपि भगवता बहुधा अत्र उक्तमस्ति। 12 वा भवतु, 18 वा भवतु, 9 वा भवतु, सर्वत्र भक्तिविषये भगवता उपदेशः कृतः। अनन्यभक्तिः इति अत्र कथ्यते भगवता। नाम एकाग्रतया परमात्मनि यदा वयं भक्तिं दर्शयामः तदा अवश्यं भगवतः अनुग्रहः भवत्येव। भगवदनुग्रहेण वयं दुःखं दूरीकृत्य सन्तोषम् अनुभवितुं शक्नुमः। इति कारणतः भक्तिसम्बद्धान् उपदेशान् अपि वयमत्र द्रष्टुं शक्नुमः। एवं भगवद्गीतायां सर्वेषां सर्वविधजनानामपि स्वजीवने आचरणार्थं योग्यः उपदेशः भगवद्गीतायाः उपदेशः। अत एव सर्वे महात्मानः भगवद्गीताविषये स्वस्वव्याख्यानं रचितवन्तः। तत्रापि श्रीशङ्करभगवत्पादाः भगवद्गीताश्लोकानां विषये व्याख्यानं भाष्यं यदा अरचयन् तदारभ्य भगवद्गीतायाः प्रसिद्धिः लोके दृश्यते। एतेन भगवद्गीतायाः महत्त्वं वयं स्पष्टरूपेण ज्ञातुं शक्नुमः। विशिष्य अत्र बालाः इदानीं वयं पारायणं कुर्मः।
अस्माकं जीवने तेन किं प्रयोजनम् एतदपि अस्माभिः ज्ञातव्यं भवति। अस्माकं विद्याभ्यासकाले वा भवतु अथवा भविष्यत्काले वा भवतु सर्वेषु कालेषु अस्माकं बुद्धिः सम्यक् रूपेण ऋजुरूपेण कार्यं कर्तुं भगवद्गीतायाः उपदेशः अत्यन्तम् आवश्यकः। एतेन सह मनसः बलवर्धनार्थं गीतायाः उपदेशः दिव्य औषधं भवितुमर्हति। अत्रैव उदाहरणं वयं पश्यामः। यदा अर्जुनस्य मनसः दौर्बल्यं दृष्टं भगवता कृष्णेन तदा मनसः दौर्बल्यं निवारयितुमेव भगवान् अत्र बहुधा उपदेशं दत्तवान्। एवमेव अन्येषामपि जीवने मनसः दृढतार्थं मनोबलवर्धनार्थं गीतायाः उपदेशः अत्यन्तम् आवश्यकः भवति। अत्युत्तमं साधनमपि भवितुम् अर्हति। अतः भगवद्गीता पारायणं गीतायाः अर्थानुसन्धानम् एतत्सर्वं सर्वस्य जीवने अत्यन्तम् उपकारम् आवहति। स्वयं श्री शङ्करभगवत्पादाः स्वभाष्ये आरम्भे प्रास्ताविकं लिखन्ति। तत्र अन्ते किं कथयन्ति वयं तद्यदि पश्यामः तदा गीतायाः आवश्यकता अथवा गीतापारायणस्य महत्त्वं वयं ज्ञातुं प्रभवामः। भगवत्पादाः कथयन्ति यतः तदर्थविज्ञाने समस्तपुरुषार्थसिद्धिः अतः तद्विवरणे यत्नः क्रियते मया इति भगवत्पादानाम् अत्र वाक्यम्। श्रीमद्भगवद्गीतायाः अर्थविवरणं नाम भाष्यं कुतो वा लिख्यते इत्यस्य अत्र उत्तरं दीयते भगवत्पादैः। भगवद्गीताध्ययनेन समस्तपुरुषार्थसिद्धिः नाम वयं पुरुषाः नाम सर्वे जनाः मनुष्याः यान् इच्छामः ताः सर्वाः इच्छाः पूरयितुं भगवद्गीता उत्तमं साधनम् इत्यतः मया अर्थविवरणं क्रियते इति लिखन्ति। अतः विद्यार्थिभिः अस्माभिः एतत्सर्वं सम्यक्तया अवगन्तव्यम्। अत एव भगवत्पादाः स्वभजगोविन्दं स्तोत्रेऽपि भगवद्गीता किञ्चिदधीता इति कथयन्ति। भगवद्गीतायाः अध्ययनम् अल्पमात्रेणापि यदि क्रियते तेन तस्य यमेन न क्रियते चर्चा तस्य मृत्युः न भवितुमर्हति। सः मृत्युञ्जयः भवति। तादृशं महत्त्वमस्ति इति भजगोविन्दं स्तोत्रेऽपि भगवत्पादाः कथितवन्तः। अतः एतादृश महत्त्वपूर्णग्रन्थः अस्ति भगवद्गीता। तस्य पारायणं गीताजयन्तिदिने अत्यन्तं श्रेष्ठम्। अत्र कालट्यां यत्र शङ्करभगवत्पादानाम् अवतारभूमिः तस्यां पवित्रभूमौ भवन्तः सर्वे मिलित्वा अद्य पारायणं कुर्वन्ति इति तु महते प्रमोदाय अहं मम आराध्यदेवं प्रार्थयामि भवतां सर्वेषां विशेषरूपेण अनुग्रहं ददातु इति। एवमेव एतस्य आयोजकानाम् अहं विशेषनारायणस्मरणानि अपि कथयामि इत्युक्त्वा अहं विरमामि। हर नमः पार्वतीपतये हर हर महादेव। सीताकान्तस्मरणं जय जय राम।